न मृत्यु केनचित् भाव्यत् कस्यचित् वा कदाचन दैवाधीनमिदं सर्वं जगस्तावर जंगमं स्ववशोऽयं न जीवोऽस्ति स्वकर्मवशः सदा तत्कर्म त्रिविधं प्रोक्तं विद्वद्भिस्तत्त्वदर्शिभिः संचितं वर्तमानञ्च प्रारब्धञ्च तृतीयकं कालकर्म स्वभावैश्च ततं सर्वमिदं जगत् न देवो मानुषं हन्तुं शक्तकालागमं विना हतं निमित्तमात्रेण हन्ति कालसनातनः यथा पिता मे निहतः सिंहेनामित्रकर्षणः तथा माता महोप्येवं युद्धे युधाजिता हतः यत्नकोटिं प्रकुर्वाणो हन्यते दैवयोगतः जीवेद्वर्षसहस्राणि रक्षणेव विना नरः नाहं बिभेमि धर्मिष्ठाः कदाचिच्च युधाजितः दैवमेव परं मत्वा सुस्थितोऽस्मि सदा नृपाः स्मरणं सततं नित्यं भगवत्या करोम्यहं विश्वस्य जननी देवी कल्याणं सा करिष्यति पूर्वार्जितं हि भोक्तव्यम् शुभं वाप्य शुभं तथा स्वकृतस्य च भोगेन कीदृक्षोको विजानतां स्वकर्मफलयोगेन प्राप्य दुःखमचेतनः निमित्तकारणे वैरं करोत्यल्पमति किल न तथाहं विजानामि वैरं शोकं भयं तथा निःशङ्कमिव सम्प्राप्तः समाजे भूभृतामिह एकाकी द्रष्टुकामोऽहं स्वयंवरमनुत्तमं भविष्यति च यद्भाव्यं प्राप्तोऽस्मि चण्डिकाज्ञयाः भगवत्या प्रमाणं मे नान्यं जानामि सम्यतः तत्कृतं च सुखं दुःखं भविष्यति च नान्यथा युधाजित् सुखमाप्नोतु न मे वैरं नृपोत्तमाः यत् करिष्यामि मे वैरं सप्राप्स्यति फलं तथा व्यासोवाच इत्युक्तास्ते तथा तेन सन्तुष्टा भुजस्थिताः सोऽपि स्वमाश्रमं प्राप्य सुस्थितसम्बभूवः अपरेह्णि शुभे काले नृपा सम्मन्त्रिता किल सुबाहुना नृपेनाथ रुचिरे वै स्वमण्डपे दिव्यास्तरणयुक्तेषु मज्जेषु रचितेषु च उपविष्टाश्च राजानः शुभालङ्करनैर्युताः दिव्यवेषधराकामं विमानेष्वमरा इव दीप्यमानास्थितास्तत्र स्वयंवरदिदृक्षया इति चिन्ता परा सर्वे तदा साप्यागमिष्यति साप्यागमिष्यति भाग्यवन्तं नृपश्रेष्ठं श्रुतपुण्यं वरिष्यति यदा सुदर्शनं दैवात् स्रजा सम्भूषयेदिह विवादो वै नृपाणं च भविता नात्र संशयः इत्येवं चिन्त्यमानास्ते
भूपामञ्चेषु संस्थिताः वादित्रघोषसुमहान् उत्थितो नृपमण्डपे अथ काशीपतिप्राह सुतां स्नातां स्वलङ्कृतां मधुकमाला संयुक्तां क्षौमावासो विभूषितां विवाहोपस्करैर्युक्तां दिव्यां सिन्धुसुतोपमां चिन्तापरां सुवसनां स्मितपूर्वमिदं वचः उत्तिष्ठपुत्री सुनसे करे धृत्वा शुभां स्रजं व्रजमण्डपमध्येद्य समाजं पश्य भूभुजां गुणवान् रूपसम्पन्नः कुलीनश्च नृपोत्तमः त्वचित्ते वसेद्यस्तु तं वृणुष्व सुमध्यते वृणुष्व सुमध्यमे देशदेशाधिपा सर्वे मञ्चेषु रचितेषु च संविष्टा पश्य तन्वङ्गी वरयस्व यथा रुचि व्यासोवाच तं तथा भाषमानं वै पितरं मितभाषिनी उवाच वचनं बाला ललितं धर्मसंयुतं शशिकलोवाच नाहं दृष्टिपते राज्ञां गमिष्यामि पितः किल कामुकानां नरेशानां गच्छन्त्यन्याश्च योषितः धर्मशास्त्रे श्रुतं तात मयेदं वचनं किल एक एव वरो नार्य निरीक्ष्य स्यान्न चापरः सती त्वं निर्गतं तस्य या प्रयाति बहुनथ संकल्पयन्ति ते सर्वे दृष्ट्वा मे भवतात्विति